ॐ जातवेदसे सुनवाम सोममराति यतो निदहाति वेदः स नः पर्षदति दुर्गाणि विश्वानावेव सिन्धुन्दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्ती वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीगुं शरणमहं प्रपद्ये सुतरसि तरसे नमः। अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा कोश्च पृथ्वी बहुलान उर्वे भवातोकायतनयाय संयोः विश्वानि नो दुर्गः जातवेदस्सिन्धुन्दरावा दुरितातिपर्षे अग्ने अत्रिवन्मनसा गृणानो अस्माकं भोद्यविता तनूनाम् मृदनाजितगं सहमानमुग्रमग्निगुं हुवेम परमाच्छदस्तात् स नः पर्षदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः प्रत्नोषिकमीड्यो अध्वरेषु सना च होतानव्यश्च सत्ये स्वाञ्चा आग्ने तनुवं पिप्रयस्वास्मभ्यं च सौभगमाय जस्वा गोभिर्जुष्टमयुजो निषिक्तं तवेन्द्रविष्णोरनुसञ्चरेम नाकस्य पृष्ठमपि संवसानो वैष्णवेर्लोक इह मादयन्ताम्। ॐ कात्यायनाय विद्महे कन्याकुमारे धीमहि तन्नो दुर्गे प्रचोदयात्। ॐ शान्तिः शान्तिः शान्तिः।